श्रीमृतसञ्जीवनकवचं श्रीगणेशाय नमः। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम कवचं प्रजयेत् सदा। सारात् सारतरं पुण्यं गुह्यात् गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनामकं समाहितमना भूत्वा शृणुस्व कवचं शुभं श्रुत्वैतदिव्यकवचं रहस्यं कुरु सर्वदा। वराभयकरो यज्वा सर्वदेव निषेवितः मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा। दधानः शक्तिमभयां त्रिमुखः षड्भुजः प्रभुः सदाशिवो अग्निरूपो मामाग्नेयां पातु सर्वदा। अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपो महादेवो दक्षिणस्यां सदावतु। खड्गाभयकरो धीरो रक्षो गणनिषेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु। पाशाभयभुजः सर्वो रत्नाकरनिषेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु। गदाभयकरः प्राणनाशकः सर्वदा गतिः वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा। खड्गाभयकरस्थो मां नायकः परमेश्वरः शरवात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः। शूलाभयकरः सर्वविद्यानामधिनायकः विश्वात्मा तथैशान्यां पातु मां परमेश्वरः। ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु। शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः। भ्रूमध्यं सर्वलोकेशस्त्रिनेत्रो लोचने वतु। भ्रूयुगमं गिरिशः पातु कर्णौ पातु महेश्वरः। नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः। जिह्वां मे दक्षिणामूर्तिर्दन्ताम्रे गिरिशोऽवतु। मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः। पिनाकी मत्करौ पातु त्रिशूली हृदयं मम। पञ्चवक्त्रहस्तनौ पातु उदरं जगदीश्वरः। नाभि पातु विरूपाक्षः पार्श्वो मे पार्वतीपतिः। कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः। गुह्यं महेश्वरः पातु मामोरुः पातु भैरवः। जानुनी मे जगद्धरता जङ्घेभे जगदम्बिका। पादौ मे सततं पातु लोकवन्द्यः सदाशिवः। गिरीशः पातु मे भार्या भवः पातु सुतान्मम। मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः। शरवाङ्गं मे सदा पातु कालकालः सदा शिवः। एतत्ते कवचं पुण्यं देवतानां च दुर्लभं। मृतसञ्जीवनं नाम महादेवेन कीर्तितं। सहस्रावर्तनं चास्य पुरश्चरणमीरितं। यः पठेत् शृणुयान्नित्यं श्रावयेस्तु समाहितः। सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते। हस्तेन वा पदा स्पृष्ट्वा व्रतं सञ्जीवयत्यसौ। आधयो व्याधयस्तस्य न भवन्ति कदाचन। कालमृत्युमपि प्राप्तमशौ जयति सर्वदा। अणिमादिगुणैश्वर्य लभते मानवोत्तमः। युद्धारम्भे पठित्वेदमष्टविंशतिवारकं। युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते। न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै। विजयं लभते देव युद्धमध्येऽपि सर्वदा। प्रातरुत्थाय सततं यः पठेत् कवचं शुभम्। अक्षयं लभते सौख्यमिहलोके परत्र च। सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः। अजरामरणो भूत्वा सदा
सदा षोडशवार्षिकः विचरत्यखिलाल्लोकान् प्राप्य भोगांश्च दुर्लभान् तस्मादिदं महागोप्यं कवचं समुदाहृतं मृतसञ्जीवनं नाम्ना दैवतैरपि दुर्लभं श्रीवसिष्ठप्रणीतं मृतसञ्जीवनस्तोत्रं सम्पूर्णम्। ॐ शाम्ब सदाशिवाय नमः। ॐ शाम्ब सदाशिवाय नमः। ॐ शाम्ब सदाशिवाय नमः। श्रीमृतसञ्जीवनकवचं श्रीगणेशाय नमः। एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम कवचं प्रजयेत् सदा सारात् सारतरं पुण्यं गुह्यात् गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनामकं समाहितमना भूत्वा शृणुस्व कवचं शुभं श्रुत्वैतदिव्यकवचं रहस्यं कुरु सर्वदा वराभयकरो यज्वा सर्वदेव निषेवितः मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा दधानः शक्तिमभयां त्रिमुखः षड्भुजः प्रभुः सदाशिवो अग्निरूपो मामाग्नेयां पातु सर्वदा अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपो महादेवो दक्षिणस्यां सदावतु खड्गाभयकरो धीरो रक्षो गणनिषेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु पाशाभयभुजः सर्वरत्नाकरनिषेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु गदाभयकरः प्राणनाशकः सर्वदा गतिः वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा खड्गाभयकरस्थो मां नायकः परमेश्वरः शरवात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः शूलाभयकरः सर्वविद्यानामधिनायकः विश्वात्मा तथैशान्यां पातु मां परमेश्वरः ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः भ्रूमध्यं सर्वलोके सश्रीनेत्रो लोचने वतु भ्रूयुगमं गिरिशः पातु कर्णौ पातु महेश्वरः नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः जिह्वां मे दक्षिणामूर्तिर्दन्ताम्रे गिरिशोऽवतु मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः पिनाकी मत्करौ पातु त्रिशूली हृदयं मम पञ्चवक्त्रहस्तनौ पातु उदरं जगदीश्वरः नाभिपातु विरूपाक्षः पार्श्वो मे पार्वतीपतिः कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः गुह्यं महेश्वरः पातु मामोरुः पातु भैरवः जानुनी मे जगद्धरता जङ्घेभे जगदम्बिका पादौ मे सततं पातु लोकवन्द्यः सदाशिवः गिरीशः पातु मे भार्या भवः पातु सुतान्मम मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः शरवाङ्गं मे सदा पातु कालकालः सदा शिवः एतत्ते कवचं पुण्यं देवतानां च दुर्लभं मृतसञ्जीवनं नाम महादेवेन कीर्तितं सहस्रावर्तनं चास्य पुरश्चरणमीरितं यः पठे चुणियान्नित्यं श्रावयेस्तु समाहितः सकाल
कालमृत्युं निर्जित्य सदायुष्यं समश्नुते हस्तेन वा पदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ आधयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तमशौ जयति सर्वदा अणिमादिगुणैश्वर्य लभते मानवोत्तमः युद्धारम्भे पठित्वेदमष्टविंशतिवारकं युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै विजयं लभते देव युद्धमध्येऽपि सर्वदा प्रातरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यमिहलोके परत्र च सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः अजरामरणो भूत्वा सदा षोडशवार्षिकः विचरत्यखिलाल्लोकान् प्राप्य भोगांश्च दुर्लभान् तस्मादिदं महागोप्यं कवचं समुदाहृतं मृतसञ्जीवनं नाम्ना दैवतैरपि दुर्लभं श्रीवसिष्ठप्रणीतं मृतसञ्जीवनस्तोत्रं सम्पूर्णम् ॐ शाम्ब सदाशिवाय नमः ॐ शाम्ब सदाशिवाय नमः ॐ शाम्ब सदाशिवाय नमः श्रीमृतसञ्जीवनकवचं श्रीगणेशाय नमः एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम कवचं प्रजयेत् सदा सारात् सारतरं पुण्यं गुह्यात् गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनामकं समाहितमना भूत्वा शृणुस्व कवचं शुभं श्रुत्वैतदिव्यकवचं रहस्यं कुरु सर्वदा वराभयकरो यज्वा सर्वदेव निषेवितः मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा दधानः शक्तिमभयां त्रिमुखः षड्भुजः प्रभुः सदाशिवो अग्निरूपो मामाग्नेयां पातु सर्वदा अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपो महादेवो दक्षिणस्यां सदावतु खड्गाभयकरो धीरो रक्षो गणनिषेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु पाशाभयभुजः सर्व रत्नाकरनिषेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु गदाभयकरः प्राणनाशकः सर्वदा गतिः वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा खड्गाभयकरस्थो मां नायकः परमेश्वरः शरवात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः शूलाभयकरः सर्वविद्यानामधिनायकः विश्वात्मा तथैशान्यां पातु मां परमेश्वरः ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः भ्रूमध्यं सर्वलोकेशश्रीनेत्रो लोचने वतु भ्रूयुगमं गिरिशः पातु कर्णौ पातु महेश्वरः नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः जिह्वां मे दक्षिणामूर्तिर्दन्ताम्रे गिरिशोऽवतु मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः पिनाकी मत्करौ पातु त्रिशूली हृदयं मम पञ्चवक्त्रहस्तनौ पातु उदरं जगदीश्वरः नाभि पातु विरूपाक्षः
पार्श्वो मे पार्वतीपतिः कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः गुह्यं महेश्वरः पातु मामोरुः पातु भैरवः जानुनी मे जगद्धरता जङ्घेभे जगदम्बिका पादौ मे सततं पातु लोकवन्द्यः सदा शिवः गिरीशः पातु मे भार्या भवः पातु सुतान्मम मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः शरवाङ्गं मे सदा पातु कालकालः सदा शिवः एतत्ते कवचं पुण्यं देवतानां च दुर्लभं मृतसञ्जीवनं नाम महादेवेन कीर्तितं सहस्रावर्तनं चास्य पुरश्चरणमीरितं यः पठेत् शृणुयान्नित्यं श्रावयेस्तु समाहितः सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते हस्तेन वा पदास्पृष्ट्वा व्रतं सञ्जीवयत्यसौ आधयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तमसौ जयति सर्वदा अणिमादिगुणैश्वर्य लभते मानवोत्तमः युद्धारम्भे पठित्वेदमष्टविंशतिवारकं युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै विजयं लभते देव युद्धमध्येऽपि सर्वदा रातिरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यमिह लोके परत्र च सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः अजरामरणो भूत्वा सदा षोडशवार्षिकः विचरत्यखिलाल्लोकान् प्राप्य भोगांश्च दुर्लभान् तस्मादिदं महागोप्यं कवचं समुदाहृतं मृतसञ्जीवनं नाम्ना दैवतैरपि दुर्लभं श्रीवसिष्ठप्रणीतं मृतसञ्जीवनस्तोत्रं सम्पूर्णम् ॐ शाम्ब सदाशिवाय नमः ॐ शाम्ब सदाशिवाय नमः ॐ शाम्ब सदाशिवाय नमः श्रीमृतसञ्जीवनकवचं श्रीगणेशाय नमः एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम कवचं प्रजयेत् सदा सारात् सारतरं पुण्यं गुह्यात् गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनामकं समाहितमना भूत्वा शृणुस्व कवचं शुभं श्रुत्वैतदिव्यकवचं रहस्यं कुरु सर्वदा वराभयकरो यज्वा सर्वदेव निषेवितः मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा दधानः शक्तिमभयां त्रिमुखः षड्भुजः प्रभुः सदाशिवो अग्निरूपो मामाग्नेयां पातु सर्वदा अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपो महादेवो दक्षिणस्यां सदावतु खड्गाभयकरो धीरो रक्षो गणनिषेवितः रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु पाशाभयभुजः सर्वो रत्नाकरनिषेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु गदाभयकरः प्राणो नाशकः सर्वदा गतिः वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा खड्गाभयकरस्थो मां नायकः परमेश्वरः शरवात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः शूलाभयकरः सर्वविद्यानामधिनायकः विश्वात्मा तथैशान्यां पातु मां परमेश्वरः ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः भ्रूमध्यं सर्वलोके
सस्त्रिनेत्रो लोचने वतु भ्रूयुगमं गिरिशः पातु कर्णौ पातु महेश्वरः नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः जिह्वां मे दक्षिणामूर्तिर्दन्ताम्रे गिरिशोऽवतु मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः पिनाकी मत्करौ पातु त्रिशूली हृदयं मम पञ्चवक्त्रहस्तनौ पातु उदरं जगदीश्वरः नाभिपातु विरूपाक्षः पार्श्वो मे पार्वतीपतिः कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः गुह्यं महेश्वरः पातु मामोरुः पातु भैरवः जानुनी मे जगद्धरता जङ्घेभे जगदम्बिका पादौ मे सततं पातु लोकवन्द्यः सदाशिवः गिरीशः पातु मे भार्या भवः पातु सुतान्मम मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः शरवाङ्गं मे सदा पातु कालकालः सदा शिवः एतत्ते कवचं पुण्यं देवतानां च दुर्लभं मृतसञ्जीवनं नाम महादेवेन कीर्तितं सहस्रावर्तनं चास्य पुरश्चरणमीरितं यः पठेत् शृणुयान्नित्यं श्रावयेस्तु समाहितः सकालमृत्युं निर्जित्य सदायुष्यं समश्नुते हस्तेन वा पदा स्पृष्ट्वा मृतं सञ्जीवयत्यसौ आधयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तमशौ जयति सर्वदा अणिमादिगुणैश्वर्य लभते मानवोत्तमः युद्धारम्भे पठित्वेदमष्टविंशतिवारकं युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै विजयं लभते देव युद्धमध्येऽपि सर्वदा रातिरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यमिहलोके परत्र च सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः अजरामरणो भूत्वा सदा षोडशवार्षिकः विचरत्यखिलाल्लोकान् प्राप्य भोगांश्च दुर्लभान् तस्मादिदं महागोप्यं कवचं समुदाहृतं मृतसञ्जीवनं नाम्ना दैवतैरपि दुर्लभं श्रीवसिष्ठप्रणीतं मृतसञ्जीवनस्तोत्रं सम्पूर्णम् ॐ शाम्ब सदाशिवाय नमः ॐ शाम्ब सदाशिवाय नमः ॐ शाम्ब सदाशिवाय नमः श्रीमृतसञ्जीवनकवचं श्रीगणेशाय नमः एवमाराध्य गौरीशं देवं मृत्युञ्जयेश्वरं मृतसञ्जीवनं नाम कवचं प्रजयेत् सदा सारात् सारतरं पुण्यं गुह्यात् गुह्यतरं शुभं महादेवस्य कवचं मृतसञ्जीवनामकं समाहितमना भूत्वा शृणुस्व कवचं शुभं श्रुत्वैतदिव्यकवचं रहस्यं कुरु सर्वदा वराभयकरो यज्वा सर्वदेव निषेवितः मृत्युञ्जयो महादेवः प्राच्यां मां पातु सर्वदा दधानः शक्तिमभयां त्रिमुखः षड्भुजः प्रभुः सदाशिवो अग्निरूपो मामाग्नेयां पातु सर्वदा अष्टादशभुजोपेतो दण्डाभयकरो विभुः यमरूपो महादेवो दक्षिणस्यां सदावतु खड्गाभयकरो धीरो रक्षो गणनिषेवितः
रक्षोरूपी महेशो मां नैऋत्यां सर्वदावतु पाशाभयभुजः सर्व रत्नाकर्निषेवितः वरुणात्मा महादेवः पश्चिमे मां सदावतु गदाभयकरः प्राणनाशकः सर्वदा गतिः वायव्यां मारुतात्मा मां शङ्करः पातु सर्वदा खड्गाभयकरस्थो मां नायकः परमेश्वरः शरवात्मान्तरदिग्भागे पातु मां शङ्करः प्रभुः शूलाभयकरः सर्वविद्यानामधिनायकः विश्वात्मा तथैशान्यां पातु मां परमेश्वरः ऊर्ध्वभागे ब्रह्मरूपी विश्वात्माधः सदावतु शिरो मे शङ्करः पातु ललाटं चन्द्रशेखरः भ्रूमध्यं सर्वलोके सश्रीनेत्रो लोचनेवतु भ्रूयुगमं गिरिशः पातु कर्णौ पातु महेश्वरः नासिकां मे महादेव ओष्ठौ पातु वृषध्वजः जिह्वां मे दक्षिणामूर्तिर्दन्ताम्रे गिरिशोऽवतु मृत्युञ्जयो मुखं पातु कण्ठं मे नागभूषणः पिनाकी मत्करौ पातु त्रिशूली हृदयं मम पञ्चवक्त्रहस्तनौ पातु उदरं जगदीश्वरः नाभि पातु विरूपाक्षः पार्श्वो मे पार्वतीपतिः कटिद्वयं गिरीशो मे पृष्ठं मे प्रमथाधिपः गुह्यं महेश्वरः पातु मामोरुः पातु भैरवः जानुनी मे जगद्धरता जङ्घेभे जगदम्बिका पादौ मे सततं पातु लोकवन्द्यः सदाशिवः गिरीशः पातु मे भार्या भवः पातु सुतान्मम मृत्युञ्जयो ममायुष्यं चित्तं मे गणनायकः शरवाङ्गं मे सदा पातु कालकालः सदा शिवः एतत्ते कवचं पुण्यं देवतानां च दुर्लभं मृतसञ्जीवनं नाम महादेवेन कीर्तितं सहस्रावर्तनं चास्य पुरश्चरणमीरितं यः पठे चुणियान्नित्यं श्रावयेस्तु समाहितः सकाल मृत्युं निर्जित्य सदायुष्यं समश्नुते हस्तेन वा पदा स्पृष्ट्वा व्रतं सञ्जीवयत्यसौ आधयो व्याधयस्तस्य न भवन्ति कदाचन कालमृत्युमपि प्राप्तमशौ जयति सर्वदा अणिमादिगुणैश्वर्य लभते मानवोत्तमः युद्धारम्भे पठित्वेदमष्टविंशतिवारकं युद्धमध्ये स्थितः शत्रुः सद्यः सर्वैर्न दृश्यते न ब्रह्मादीनि चास्त्राणि क्षयं कुर्वन्ति तस्य वै विजयं लभते देव युद्धमध्येऽपि सर्वदा रातिरुत्थाय सततं यः पठेत् कवचं शुभम् अक्षयं लभते सौख्यमिहलोके परत्र च सर्वव्याधिविनिर्मुक्तः सर्वरोगविवर्जितः अजरामरणो भूत्वा सदा षोडशवार्षिकः विचरत्यखिलाल्लोकान् प्राप्य भोगांश्च दुर्लभान् तस्मादिदं महागोप्यं कवचं समुदाहृतं मृतसञ्जीवनं नाम्ना दैवतैरपि दुर्लभं श्रीवसिष्ठप्रणीतं मृतसञ्जीवनस्तोत्रं सम्पूर्णम् ॐ शाम्ब सदाशिवाय नमः ॐ शाम्ब सदाशिवाय नमः ॐ शाम्ब सदाशिवाय नमः।